हरिः ओम् ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ चतुर्थोऽध्यायः ज्ञानकर्मसन्न्यासयोगः। श्रीभगवानुवाच इमौ इमौ विवस्वते योगं प्रोक्तवानहमव्ययम् विवस्वान्मनवे प्राग मनुरिक्ष्वाकवे ब्रवीत् एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः स काले नेकमहता योगो नष्टः परन्तप स एवायं मया तेत्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्येतुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतत् विजानीयाम् त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहौ वेद सर्वाणि न त्वौ वेत्त परन्तप अजोऽपि सन्नव्ययात्मा भूतानमीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवां यात्ममायया यथा यथा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय सुदुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यम् एवयो वेत्ति तत्त्वतः त्वत्पादेकं पुनर्जन्म नैति मामेति सोऽर्जुन वीतरागभयक्रोधाः मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा भूता मद्भावमागताः ये यदा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्ते हि देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजाम् चतुर्वर्ण्यं मया सृष्टं गुणकर्म विपाकशः तस्य कर्तारमपि मां विद्यकर्तारमव्ययम् न मां कर्माणि लिपन्ति न मे कर्मफले स्पृहा इति मायोऽपि जानाति कर्मभिर्न स पद्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरभिमुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे सुभात् कर्ममनुह्यापि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गगना कर्मणो गतिः कर्मण्यः कर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स बुद्धिः कृत्स्न कर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमहुः पण्डितं बुधाः त्यक्त्वा कर्मफलासङ्गम् नित्यतृप्तो निराश्रयः कर्मण्यप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यत चित्तात्मा
त्यक्त सर्वपरिग्रहः शरीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यत्कृच्छालाभसन्तुष्टः त्वन्त्वातीतो विमत्सरक समसिद्धावसिद्धौ च कृत्वापि न निबध्यते कथं कथसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसक यज्ञा यज्ञायाचरतः कर्म समक्रं प्रविलीयते ब्रह्मार्पणं ब्रह्म हविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्म कर्म समाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावापरे यज्ञं यज्ञनैवोपजुह्वति श्रोत्रातीन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दातीन् विषयानन्ये इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपते द्रव्ययज्ञास्तपोयज्ञाः योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतः संशितवृताः अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञवितक यज्ञक्षपितकल्मषाः यज्ञशिष्टामृतभुजः यान्ति ब्रह्म सनातनं नायल्लोकेऽस्त्य यज्ञस्य कुतोऽन्यः कुरु सत्तम एवं बहुविधा यज्ञाः वितता ब्रह्मणो मुखे कर्मजान् वित्ति तान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयात् यज्ञात् ज्ञानयज्ञः परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तत्वित्ति प्रणिपातेन परिप्रश्नेन सेवया उपदेश्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवैयास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यतो मयि अपि चेतसि पाप्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि यतैतांसि समिद्धोऽग्निः भस्मासात् कुरुतेऽर्जुन ज्ञानिनाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावाल्लभते ज्ञानं तत्परः संयतेन्द्रियक ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अन्याश्चाश्रद्धादानश्च संशयात्मा विनश्यति नायल्लोकोऽस्ति न परः न सुखं संशयात्मनः योगसन्न्यास्तकर्माणं ज्ञानसञ्चिन्न संशयम् आत्मपन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मात् ज्ञानसम्भूतं ज्ञानासिनात्मनः चित्वैनं संशयं योगम् अतितिष्ठोत्तिष्ठ भारत
ॐ तत्सत् इति श्रीभगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः। श्रीकृष्णार्पणमस्तु। ॐ श्रीपरमात्मने नमः। अथ श्रीमद्भगवद्गीताम् अथ पञ्चमोऽध्यायः कर्मसन्न्यासयोगः। अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेययेतयोरेकम् अन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। ज्ञेयः स नित्यसन्न्यासी यो न त्वेष्टि न काङ्क्षति नित्वन्तो हि महाभागो सुखं बन्धात् प्रमुच्यते। साङ्ख्ययोगो पृथक् बालागा प्रवर्तन्ति न पण्डितागा एकमाप्यास्थितः सम्यक् उभयोर्विन्दते फलम् यत् प्राप्यते स्थानं तद्योगैरभिगम्यते। एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति सन्न्यासस्तु महाभागो दुःखमाप्तुमयो गतः। योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियक सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववेत् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्यादया कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्पसाम् कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वा शुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्टिकीम् अयुक्तः कामकारेण फले शक्तो निपत्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखौ वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावास्तु प्रवर्तते न तत्ते कस्यचित् पापं नैव सुकृतौ विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तज्ज्ञानं येषान्नाशितमात्मनः तेषामादित्यवज्ञानं प्रकाश्यति तत्परम् तदत् तद्बुद्ध्यस्तदात्मानः तन्निष्ठास्तत्परायणाः कच्चिन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः विद्याविनयसम्पन्ने ब्रह्मणे कविहस्तिनीं शुनि चैव स्वपाके च पण्डिता समदर्शिनः एकैव तर्जितः सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न प्रकृष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य च प्रियं स्थिरबुद्धिरसम्मूढाः ब्रह्मविद् ब्रह्मणि स्थितः
पाक्यस्पर्शे स्वसक्तात्मा विन्दन्त्यात्मनि यत् सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते ये की संस्पर्शजा योगाः दुःखे योनय एव ते आत्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधभववेगं स युक्तः स सुखी नरकं योगन्तः सुकोऽन्तरारामः तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैता यतात्मानः सर्वभूताहिते रताः कामक्रोधवियुक्तानां यदिनाय यदचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुषैवान्तरे भ्रुवोः प्राणापानो समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः विगतेच्छा भयक्रोधः यशः सदा मुक्त एव सः भोक्तारय्यतपसां सर्वलोकमहेश्वरं सुकृतं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः। ॐ श्री परमात्मने नमः। अथ श्रीमद्भगवद्गीता अथ षष्ठोऽध्यायः। अथ आत्मसंयमयोगः। श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः यं सन्न्यासमिति प्रागुः योगन्तं वित्ति पाण्डव न ह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन आरुरुक्षेर्मुनेर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते यथा हीनेन्द्रियार्थेषु न कर्मस्वनुषज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्ततोच्यते उद्धरेतात्मनात्मानं नात्मानमवसादयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुवे वर्तेतात्मैव शत्रुवत् चिदात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानवमानयोगो ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्ठाश्मकाश्चनः सुकृन्मित्रार्युदासीन मध्यस्थत्वेष्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशेष्यते योगी युञ्जीत सततम् आत्मानं रकसि स्थितः एकाकी यदचित्तात्मा निराशीरपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्चरितन्नादिनीचं चैलाजीन
कुशोत्तरं तत्रैकाग्रं मनः कृत्वा यदचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये समं कायशिरो ग्रीवं धारयन्नचलं स्थिरकं सम्प्रेक्ष्य नासिकाग्रं स्वं तिशशाणवलोकयन् प्रशान्तात्मा प्रशान्तात्मा विगतभिः ब्रह्मचार्यवृते स्थितक मनः संयम्य मच्चिन्तक युक्त आसीत मत्परक युज्यन्नेवं सदात्मानं योगी नियतमानसक शान्तिर्निर्वाणपरमां मत्संस्थामधिगच्छति नात्यश्नतस्तु योगोऽस्ति न चैकान्तमनश्नतक न चातिस्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्तहाराविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनयतञ्चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते तथा यथा दीपो निवातस्तक नेङ्गते सोपमा स्मृता योगिनो यदचित्तस्य युञ्जतो युञ्जतो योगमात्मनः यत्रो परमेतचित्तं निरुद्धयोगसेवयां यत्र सैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमात्यन्तिका यत्तत् बुद्धिग्राह्यमतीन्द्रियं वेति यत्र न चैवायं स्थितश्चलति तत्त्वतः यल्लब्ध्वा चापरल्लाभं मन्यतेनाधिकण्ठतां यस्मिन् स्थितितो न दुःखेन कुरुणाभिविचाल्यते तौ विद्या दुःखसंयोगवियोगयोगसंज्ञितं स निश्चयेन योक्तव्यक योगो निर्विण्णचेतसां सङ्कल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनयं यसमन्ततः शनैः शनैरुपरमेत् शनैरुपरमेत् बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो निश्चरति मनः चञ्चलमस्थिरं ततस्ततो नियम्यैतत् आत्मन्येव वशन्नयेत् प्रशान्तमनसां ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषं युज्यन्नेवं सदात्मानं योगी विगतकल्मषक सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्तमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनक यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याकर्ण प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितै यो मा भजत्येकत्वमास्थितक सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखौ वा यदि वा दुःखं स योगी परमो मतक
अर्जुन उवाच योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्या कन्न पश्यामि चञ्चलत्वा स्थितिं स्थिरां चञ्चलं हि मनः कृष्ण प्रमाथि फलवत्तृटं तस्या कन्निग्रहं मन्ये वायोरिव सुदुष्करं श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहञ्चलम् अभ्यासेन स्तु कौन्तेय वैराग्येण च गृह्यते असंयतात्मना योगः दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुमुपायतः अर्जुन उवाच यदि श्रद्धयोपेतक योगच्चलितमानसक अप्राप्य योगसंसिद्धिं कामं गतिं कृष्ण गच्छति कच्चिन्नोपयविपृष्टक छिन्नाप्रमिव नश्यति अप्रतिष्ठो महाभागो विमूढो ब्रह्मणः पति एतन्मे संशयं कृष्ण चेतुमर्कस्य शेषतः तदन्यः संशयस्यास्य चेता न ह्युपपद्यते श्रीभगवानुवाच पार्थ नैवेकनामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तदा गच्छति दुर्गतिं तात गच्छति प्राप्य पुण्यकृता लोकान् उषित्वा शाश्वती समाः शुचीनां श्रीमतां के योगप्रष्ठोऽपि जायते अथवा योगिनामेव कुले भवति धीमताम् एतत्ते दुर्लभतरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यदते च ततो भूयक संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्मादिवर्तते प्रयत्नात्यतमानस्तु योगी संशुद्धकिल्बिषक अनेकजन्म संसिद्धः ततो याति परां गतिं तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्म कर्मप्यशादिको योगी तस्मात् योगी भवार्जुन योगिनामपि सर्वेषां मत्कथेनान्तरात्मनां श्रद्धावान् भजते यो मां सा समे युक्ततमो मतक ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः। श्रीकृष्णार्पणमस्तु।